जदन्नेनातिरोहति एतावानस्य सोऽजयौश्चपुरुषः पादोऽस्य विश्वभूतानि त्रिपादस्यावृतद्दिवि त्रिपादोत्वं दैकुरुषः पादोऽस्य भवत्पुरः ततो विध्वन् ततो विराडजायत विराजो स जातो तस्माद्यज्ञात् सर्वभूताः संभृतं पशुस्ताश्चक्रे वायव्या तस्माद्यज्ञात् सर्वभूतरेचाः सामा छन्दागुषि जज्ञिरे तस्माद्यजुः तस्मादस्वा अजायन्त गावो हजज्ञिरे तस्मात् जाता अजावयः तञ्जज्ञं बर्हिः तेन देवा जत्पुरुखं मुखं किमस्यासीत् ब्राह्मणस्य ऊरुतदस्य जदवैश्याः पदव्यागुशूद्रो श्रोत्राद्वायुश्च प्राणश्च नाभ्या पदव्यां भूमिर्दिशाः श्रोत्रादधा लोकाव जत्पुरुषेण जज्ञमतन्वत् वसन्तो स्यासीत् शरद्रविः सप्तास्या देवा जद्यज्ञन् जज्ञेन जज्ञमयजन्त देवास्तानि धर्माणि प्रथमान्यासन्न तेहना ओम सर्वे खाम्बाय खब्बेदाना गोरासोजस्याम सर्वे खामे वैनामे तद्वेदाना गोरसेना भिखिंचरि अमृताभिषेकोस्तु अभिषेक स्नानं शुद्धोदक स्नानं शुद्धाजमनीयं समर्पयामि वस्त्रादि उपचारैः सम्पूज्य ओम शुद्धबालाः सर्व